च मे शयनं च मे सुषं च मे रुद्धं च मारुद्धिश्च मे सत्यं च मे क्लुप्तिश्च मे मन्ति च मे सुमतिश्च मे हरः ॐ मे भगश्च मे द्रविणं च मे यन्ता च मे धर्ता च मे क्षेमश्च मा धृतिश्च मे विश्वं च मे मयमहश्च मे स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु विनियोगः अग्निहोत्रात्मने अंगुष्ठाभ्यां नमः दर्शपूर्णमास्यात्मने तर्जने नमो नमः नमस्वभ्यश्वपतिभ्यश्च भो नमः भवाय च रुद्राय च नमः शर्वाय च पशुपतये च ईरष्टमाय च स्मृते च नमो ह्याम्याय च क्षेम्याय च नमो मेघ्याय च विद्युत्याय च नमः प्रथमाय च नमः सुषेणतः च शूरो येषां किञ्चनाममत्त याथैर्षजितयानुमृतजीवसे गुं रुद्राय तपसिने कपर्दिने द्विपराः तस्माद्यज्ञा सर्वभूतः निजज्ञिरे चन्दागुं सृजज्ञिरे तस्मात् हीर्ष्यते लक्ष्मीश्च पत्न्यो अहो पार्श्वे नक्षत्राणि रूपं शं नो अस्तु द्विपदे शं चतुष्पदे वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमः सर्वेभ्यो सर्वशर्वेभ्यो नमस्ते शिवो मे अस्तु सदा शिवो